श्री हरये नमः। संप्राप्तो मथुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीं ईक्षितुम् प्रापो राजपथं चिरश्रुतिधृत व्यालोक कौतूहल स्त्री पुंसोद्यत गण्य पुण्य निगलैः आकृष्यमाणो नु किम् त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवर्ध्योषितः सम्प्राप्ता विलसत्पयोधररुचौ लोला भवद्दृष्टिवत् हारिण्यस्त्वदुरस्थली वदैते मन्दस्मितप्रौढिवत् नैर्मल्योलसिताः कचौघरुचिवत् राजत्कलापाश्रिताः तासामाकलयन् अपाङ्गबलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृताः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं दोषेण वेषोचितं दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मना मालाभिस्तबकैः स्तवैरपि पुनः मालाकृता मालितो भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते कुब्जाम् अब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागेतया दत्ते साधु किलाङ्गरागमददाः तस्या महान्तं हृदि चित्तस्थां ऋजुतामथ प्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण ताम् उदरयः तावज्जगत्सुन्दरी तावन्निश्चितवैभवाः तव विभो नात्यन्तपापाजनाः यत्किञ्चिद्धदते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादिकिञ्चन गदा मार्गे निबद्धाञ्जलिः नातिष्ठम्बतः यतोऽध्य विपुला आर्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेपदात्रयातया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममः हर्षोल्ललद्देवकी वक्षोजप्रगलत्पयोरसमिषात् वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णा समरोपयः किल समाक्राक्षीरभाङ्क्षीरपि श्वक्कं सक्षपणोत्सवस्य पुरतः प्रारम्भतुर्योपमश्चापध्वंसमहाध्वनिः तव विभो देवान् अरोमाञ्चयत् कंसस्यापि च वेपतुः तदुदितः कोदण्डखण्डत्वयि चण्डाभ्याहत रक्षिपूरुषरवैः हृत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम्
श्रीदाम्ना सह राधिका विरहजम् खेदं वदन् प्रस्वपन् आनन्दन् अवतार कार्य घटनात् वातेश संरक्षमाम् गोपिका जीवन स्मरणम् गोविंदा गोविंदा।